ओम नमो भगवते वासुदेवाय। अथ पंचमोऽध्यायः। ऋषभुवाच नायं देहो देहभाजां नृलोके कष्टान् कामानर्हते विडभुजां ये तपो दिव्यं पुत्रकायेन सत्त्वं शुद्धेदस्मात् ब्रह्मसौख्यं त्वनन्तं महत्सेवां द्वारमाहुर्विमुक्तेस्तमोद्वारं योषितां सङ्गिसङ्गम् महान्तस्ते समचित्ताः प्रशान्ता विमन्यवः सुहृदः साधवो ये एवामयि से कृतसौहृदार्था जनेषु देहं भरवार्तिकेषु गृहेषु जायात्मजरातिमत्सो न प्रीतियुक्ता यावदर्थाश्च लोके नूनं प्रमत्तः कुरुते विकर्म यदिन्द्रियप्रीतय आपृणोति न साधु मन्ये यत आत्मनो यमसन्न विक्लेशद आस देहः पराभवस्तावदबोधजातो यावन्न जिज्ञासत आत्मतत्त्वं यावत् क्रियास्तावदिदं मनो वै कर्मात्मकं येन शरीरबन्धः एवं मनः कर्मवशं प्रयुङ्क्ते अविद्ययात्मन्युपधीयमाने प्रीतिर्न यावन्मयि वासुदेवे न मुच्यते देहयोगेन तावत् यदा न पश्यत्य यथा गुणेहां स्वार्थे प्रमत्तः सहसा विपश्चित् गतस्मृतिर्विन्दति तत्र तापानासाद्यमैथुन्यमगारमज्ञः पुंसस्त्रिया मिथुनी भावमेतं तयोर्मिथो हृदयग्रन्थिमाहुः अतो गृहक्षेत्रसुताप्तवित्तैर्जनस्य मोहोऽयमहं ममेति यदा मनो हृदयग्रन्थिरस्य कर्मानुबद्धो दृढ आश्लथेत तदा जनः सम्परिवर्तते स्माद्मुक्ता परं यात्यतिहाय हेतुम् हंसे गुरौ मयि भक्त्यानुवृत्त्या वितृष्णया द्वन्द्वतितिक्षया च सर्वत्र जन्तोर्व्यसनावगत्या जिज्ञासया तपसे हानिवृत्त्या मत्कर्मभिर्मत्कथया च नित्यं मद्देव संगात् गुणकीर्तनान्मे निर्वैरसाम्योपशमेन कुत्रा जिहासया देहगेहात्मबुद्धे अध्यात्मयोगेन विविक्तसेवया प्राणेन्द्रियात्माभिजयेन सद्यक् सच्छ्रद्धया ब्रह्मचर्येण सस्वधसम्प्रमादेन यमेन वाचाम् सर्वत्र मद्भावविचक्षणेन ज्ञानेन विज्ञानविराजितेन योगेन धृत्युद्यमसत्त्वयुक्तो लिङ्गं व्यपोहेत् कुशलोऽहमाख्यम् कर्माशयं हृदयग्रन्थिबन्धमविद्यया साधितमप्रमत्तः अनेन योगेन यथोपदेशं सम्यग् व्यपोह्यो परमेत योगात् पुत्रांश्च शिष्यांश्च नृपो गुरुर्वा मल्लोककामो मदनुग्रहार्थः इत्थं विमन्युरनुशिष्या ततज्ज्ञान्न योजयेत् कर्मसु कर्ममूढान् कं योजयन्मनुजोऽर्थं लभेत निपातयन्नष्टदृशं हि गर्ते लोकः स्वयं श्रेयसि नष्टदृष्टिर्योऽर्थान् समीहेत निकामकामः अन्योन्यवैरः सुखलेशहेतोरनन्तदुःखं च न वेदमूढः कस्तं स्वयं तदभिज्ञो विपश्चिद् अविद्यायामन्तरे वर्तमानम् दृष्ट्वा पुनस्तं सघृणाकुबुद्धिं प्रयोजयेदुत्पथगं यथान्धम् गुरुर्न स स्यात् स्वजनो न स स्यात् पिता न स स्यात् जननी न सा स्यात् दैवं न तत्स्यान्न पतिश्च स स्यान् न मोचयेद्य समुपेतकृद्मृत्युम् इदं शरीरं मम दुर्विभाव्यं सत्त्वं हि मे हृदयं यत्र धर्मः पृष्ठे कृतो मे यदधर्म आराद् अतो हि मां वृषभं प्राहुरार्याः तस्माद् भवन्तो हृदयेन जाताः सर्वे महीयान् सममुंसनाभम् अक्लिष्टबुद्ध्या भरतं भजध्वं शुश्रूषणं तद्भरणं प्रजानाम् भूतेषु वीरुद्भ्य उदुत्तमा ये सरीसृपास्तेषु सबोधनिष्ठा ततो मनुष्याः प्रमथास्ततोऽपि गन्धर्वसिद्धा विबुधानुगाये देवासुरेभ्यो मघवत्प्रधाना दक्षादयो ब्रह्मसुतासु तेषाम् भवः परासोऽथ विरिञ्चि वीर्यः समत्परोऽहं द्विजदेवदेवः न ब्राह्मणैस्तुलये भूतमन्यत् पश्यामि विप्राः किमतः परन्तो यस्मिन्द्रिभिः प्रहुतं श्रद्धयाहमश्नामि कामं न तथाग्निहोत्रे धृता तनूरुसती मे पुराणी येनेह सत्त्वं परमं पवित्रं समोदमः सत्यमनुग्रहश्च तपस्तितिक्षानुभवश्च यत्र मत्तोऽपि नन्तात् परतः परस्मात् स्वर्गापवर्गाधिपतेर्न किञ्चित् येषां किमुस्यादितरेण तेषामकिञ्चनानां मयि भक्तिभाजाम्
सर्वाणि मध्यस्नतया भवद्भिश्चराणि भूतानि सुता ध्रुवाणि सम्भावितव्यानि पदे पदे वो विविक्तदृग्भिस्तदुदाहरणं मे मनोवचोदृक्करणे हि तस्य साक्षात्कृतं मे परिबर्हणं हि विना पुमान्येन महाविमोहात् कृतान्तपाशान् न विमोक्तुमीशेत्। श्रीशुकुवाच एवमनुशास्यात्मजान् स्वयमनुशिष्टानपि लोकानुशासनार्थं महानुभावः परं सुहृद् भगवान् सभापदे शुभशमशीला नामुपरतकर्मणां महामुनीनां भक्तिज्ञानवैराग्यलक्षणं पारमहंस धर्ममुपशिक्षमाणः स्वतनय सतज्येष्ठं परं भागवतं भगवज्जनपरायणं भरतं धरणिपालनायाभिषिच्य स्वयं भवन् एवोर्वरित शरीर मात्र परिग्रह उन्मत्त इव गगन परिधानः प्रकीर्ण केश आत्मन्यारोपित हवनीयो ब्रह्मावर्तात् प्रव्राज जडान्धमूकवधिरविशाचोन्मादकवधवधूत वेशोऽभिभाष्यमाणोऽपि जनानां गृहीत मौनव्रतस्तूष्णीं बभूव। तत्र तत्र पुरग्रामाकर खेट वाट खरवट शिविर ब्रज घोष सार्थगिरिवनाश्रमादिस्वनुपथमव निचरावसदैः परिभूयमानो मक्षिकाभिर्यौवन गजस्तर्जन ताडनावमेह नष्ठीवन ग्रावस्कृद्रजः प्रक्षेप पूतिवादुरुक्तैस्तद्विगणयन्ने वासत् संस्थान एतस्मिन् देहोपलक्षणे सदपदे उभयानुभवस्वरूपेण स्वमहिमावस्थाने न समारोपिताहं ममाभिमानत्वादविखण्डितमनाः पृथिवीमेकचरः परिबभ्राम अधिसुकुमार चरणोरः स्थल विपुल बाहुं सकल वदनाद्यवय विन्यासः प्रकृति सुंदर स्वभावहास सुमुखो नव नलिन्दलायमान शिशिर तारारुलायत नयन रुचिरः सदृश शुभ कपोल कर्ण कंठनाशो विगूढ़ स्मित वदन महोत्सवेन पुरवनितानां मनसि कुसुम सरासन मुक्तधानः परावलंबमान कुटिल जटिल कपिश केश भूरिभारो वधूत मलिन निज शरीरेण ग्रहगृहीयतीवादृश्यत यर्हि वावश भगवान् लोकमिमं योगस्याद्धा प्रतीपमिवाचक्षाणस्तत्प्रतिक्रिया कर्म बीभत्सितमिति व्रतमाजगर्मास्थितः सयान एवास्नात् विपदि खादत्यो मेहति हदति स्म चेष्टमान् उच्चरित आदिग्धोद्देशः तस्य हयः पुरीश्वरभिसौगन्ध्यवायुस्तं देशं दशयोजनं समन्तात् सुरभिं चकार एवं गोमृगकाकचर्यया व्रजस्तिष्ठन्नासीनः शयानः काकमृगगोचरितः पिबति खादत्यो मेहति स्म इति नानायोगचर्याचरणो भगवान् कैवल्यपतिर्षभो विरत परं महानन्दानुभव आत्मनि सर्वेषां भूतानामात्मभूते भगवति वासुदेव आत्मनो व्यवधानानन्तरोदर भावेन सिद्ध समस्तार्थ परिपूर्णौ योगैश्वर्याणि वैहायस मनोजवान्तरधान परकाय प्रवेश दूरग्रहणादीनि यदृच्छयोपगतानि नाञ्जसाद् नृपहृदयेनाभिनन्दत। ओम स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे